एम आकाशवाणी। संप्रति वार्ताः श्रूयन्ताम् प्रवाचिका निधि तिवारी। आदौ मुख्य वार्ताः। प्रधानमंत्री नरेन्द्र मोदी ह्यः रायसीना संवाद इत्यस्य उद्घाटनं कृतवान्। अवसरेऽस्मिन् यूरोपीय आयोगस्य अध्यक्षा मुख्य अतिथित्वं सम्प्राप्तवती। उभाभ्यां नेतृभ्यां भारतीय संघस्य कार्यनीतिक सहयोगे प्रगतेः समीक्षा कृता। प्रधानमंत्री नरेन्द्र मोदी अद्य केरलस्थस्य ब्रह्म विद्यालयस्य शिवगिरी यात्रायाः स्वर्ण जयन्त्याश्च 90तमस्य वर्षपूर्ति अवसरस्य अवसरेऽस्मिन् एकं कार्यक्रमं सम्बोधयिष्यति। सूचना प्रसारण मन्त्रालयेन 10 भारतीय यूट्यूब वाहिनीषु 6 पाकिस्तानीय यूट्यूब वाहिनीषु प्रतिबन्धः कृतः। अपि च क्रीडा वार्ता। आईपीएल इति विंशति प्रतिविंशति क्रिकेट श्रृंखला प्रतिस्पर्धायां पंजाब किंग्स दलेन चेन्नई सुपर किंग्स दलं 11 धावनांकैः पराजितम्। प्रियाः श्रोतारः, देशे कोविड महामारी संकटं इदानीमपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधं अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु, मुखनासिकावरकं धारयन्तु, दैहिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि समवधानतापि। इदानीं वार्ताः विस्तरेण। प्रधानमंत्री नरेन्द्र मोदी ह्यः रायसीना संवाद इत्यस्य उद्घाटनं कृतवान्। अवसरेऽस्मिन् यूरोपीय आयोगस्य अध्यक्षा मुख्यातिथित्वं कृतवती। विभिन्नानां देशानां प्राक्तन प्रधानमन्त्रिभिः समं अन्ये चापि गणमान्य जनाः संवादेऽस्मिन् सहभागित्वं विधीतवन्तः। त्रिदिवसीयेऽस्मिन् आयोजने लोकतन्त्रतः प्रौद्योगिकी वैश्विक स्वास्थ्यम् इत्यादिभिः समं हिन्द प्रशान्त क्षेत्रान्तं यावद् सामयिकाः षड्बिन्दवः प्रामुख्येन चर्चिष्यन्ते। प्रधानमन्त्री नरेन्द्र मोदी अद्य केरलस्थस्य ब्रह्म विद्यालयस्य शिवगिरि यात्रायाः स्वर्ण जयन्त्याश्च 90तमस्य वर्षपूर्त्यवसरस्य अवसरे एकं कार्यक्रमं सम्बोधयिष्यति। एकस्मिन् ट्वीट सन्देशे श्रीमोदी प्रावोचत् यत् देशस्य विभिन्न क्षेत्रेषु शिवगिरि मठस्य स्मारकीय योगदानं अभूतपूर्वं वर्तते। असौ पुनः कथितवान् यत् शिवगिरि मठेन श्रीनारायण गुरोः शिक्षाः लोकप्रियाः विनिर्मिताः, तत्रैव स्वास्थ्य शिक्षा सेवासु क्षेत्रेषु उचितं कार्यं निष्पादितम्। प्रधानमन्त्री नरेन्द्र मोदी ह्यः नवदेहल्यां यूरोपीय आयोगस्य अध्यक्षया उर्सुला वॉन डेर लियन इत्यनया साकं संवादम् अकरोत्। उभाभ्यां नेतृभ्यां भारतीय संघस्य कार्यनीतिक सहयोगे प्रगतेः समीक्षा कृता। समीक्षित विषयेषु व्यापार विनिमयः, जलवायुः, सांख्यिकीय प्रविधिः, जनसंपर्क क्षेत्र इत्यादीनि कार्याणि सम्मिलितानि आसन्। उभाभ्यां देशाभ्यां नेतृभ्यां युक्रेन संघर्षतः निसृतयोः आर्थिक राजनीतिकयोः प्रभावयोः सचर्चा सम्पादिता। सूचना प्रसारण मन्त्रालयेन 10 भारतीय यूट्यूब वाहिनीषु अथ 6 पाकिस्तानीय यूट्यूब वाहिनीषु प्रतिबन्धः कृतः। मन्त्रालयेन कथितं यत् एताः वाहिन्यः देशे भयोत्पन्नं संवर्धयितुं, साम्प्रदायिक विद्वेषं च साधयितुं मिथ्याप्रचारं साधयन्ति। एतदर्थं 16 यूट्यूब वाहिनीषु प्रतिबन्धः कृतः। कृषि प्रसंस्करण खाद्य उत्पाद निर्यात विकास प्राधिकरणस्य भारतीय व्यापार संवर्धन संगठनस्य च सहयोगेन नवदेहल्याः प्रगति मैदान इत्यस्मिन् स्थले एशिया समूहस्य बृहत्तमः अन्ताराष्ट्रिय खाद्य एवं आतिथ्य मेलापकः आहार विंशति द्वाविंशति इति समायोज्यते। इण्डियन प्रीमियर लीग विंशति प्रतिविंशति इत्यस्यां क्रिकेट श्रृंखलायां ह्यः मुम्बय्याः वानखेड़े क्रीडांगणे पंजाब किंग्स दलेन चेन्नई सुपर किंग्स दलम् 11 धावनांकैः पराजितम्। तत्रैव अद्य सायं 7:30 रॉयल चैलेंजर्स बेंगलुरु दलस्य प्रतिस्पर्धा राजस्थान रॉयल्स दलेन साकं भविष्यति।